श्री गायत्री कवच। नारद उवाच। स्वामिन् सर्वजगन्नाथ संशयोऽस्ति मम प्रभो। चतुष्षष्टिकलाभिज्ञ पातकाद्योगविद्वर। मुच्यते केन पुण्येन ब्रह्मरूपः कथं भवेत्। देहश्च देवतारूपो मन्त्ररूपो विशेषतः। कर्म तच्छ्रोतुमिच्छामि न्यासं च विधिपूर्वकम्। ऋषिश्चन्दोदिदेवं च ध्यानं च विधिवत् प्रभो। नारायण उवाच। पठनाद्धारणात्मर्थ्यः सर्वपापैः प्रमुच्यते। सर्वान् कामानवाप्नोति देवी रूपश्च जायते। गायत्री कवचस्यास्य ब्रह्मविष्णुमहेश्वरः। ऋषयो ऋग्यजुस्सामाथर्वछन्दांसि नारद। ब्रह्मरूपा देवतोक्ता गायत्री परमा कला। तद्बीजं भर्गे इत्येषा शक्तिरूपा मनीषिभिः। कीलकं च धियः प्रोक्तं मोक्षार्थे विनियोजयेत्। न्यासः तत्सवितुश्च हृदये वरेण्यं शिरसि न्यसेत्। भर्गो देवस्य शिखायां कवचे धीमहीति च। धियो यो नस्तथा नेत्रे त्वस्त्राय च प्रचोदयात्। ध्यानम् मुक्ता विद्रुमहे मनीलधवलच्छायैर्मुखैस्त्रीक्षणैः युक्तामिन्दुकलानिबद्धमुकुटां तत्त्वार्थवर्णात्मिकाम्। गायत्री वरदाभयाङ्कुशकशाञ्चूलं कपालं गुणं। शङ्खं चक्रमथारविन्दयुगलं हस्तैर्वहन्तीं भजे। रक्षा कवच। गायत्री पूर्वतः पातु सावित्री पातु दक्षिणे। ब्रह्मसन्ध्यां तु मे पश्चात् उत्तरायां सरस्वती। पार्वती मे दिशं रक्षेत् पावकीं जलशायिनी। यातु धानी दिशं रक्षेत् यातु धानं भयङ्करी। पावमानी दिशं रक्षेत् पवमानविलासिनी। दिशं रौद्री च मे पातु रुद्राणी रुद्ररूपिणी। ऊर्ध्वब्रह्माणि मे रक्षेत् अधस्तात् वैष्णवी तथा। एवं दशदिशो रक्षेत् सर्वाङ्गं भुवनेश्वरी। पदस्पर्श कवच। तत्पदं पातु मे पादौ जङ्घे मे सवितुः पदम्। रेण्यं कटिदेशे तु नाभिं भर्गस्तथैव च। देवस्य मे तु हृदये धीमहीति च गल्लयोः। धियः पदं च मे नेत्र यः पदं मे ललाटकम्। नः पदं पातु मे मूर्ध्नि शिखायां मे प्रचोदयात्। अक्षरस्पर्श कवच। तत्पदं पातु मूर्धानं सकारः पातु बालकम्। चक्षुषी तु विकारार्णः तूकारस्तु कपोलयोः। नासपुटेर्वकारार्णो रेकास्तु मुखे तथा। नीकार ऊर्ध्वमोष्टं तु यकारस्त्वधरोष्टकम्। हास्य मध्ये बकारार्णो गोङ्कारश्चुबुके तथा। देकारः कण्ठदेशे तु वकारः स्कन्धदेशकम्। स्यकारो दक्षिणं हस्तं धीकारो वामहस्तकम्। मकारो हृदयं रक्षेत् हीकारः उदरे तथा। धीकारो नाभिदेशे तु योकारस्तु कटिं तथा। गुह्यं रक्षतु योकार ऊर्ध्वौ नः पदाक्षरम्। प्रकारो जानुनी रक्षेत् चोकारो जङ्घदेशकम्। दकारोऽङ्गुल्यदेशे तु याकारः पदयुग्मकम्। तकार व्यञ्जनं चैव सर्वाङ्गं मे सदावतु। फलरूपता। इदं तु कवचं दिव्यं बाधाशतविनाशनं। चतुष्षष्टिकलाविद्या दायकं मोक्षकारकम्। मुच्यते सर्वपापेभ्यः परं ब्रह्मादिगच्छति। पठनाच्छ्रवणाद्वापि गोसहस्रफलं लभेत्। इति श्रीनारदनारायणसंवादे गायत्री कवचं सम्पूर्णम्।